दशमस्कन्धः अथ त्रिंशोऽध्यायः 30th chapter from sloka 26 तैस्तैः पदैस्तत्पदवी अन्वीक्षन्त्योऽग्रतो बलाः बद्ध्वा पदैः सुपृक्तानि विलोक्यार्ता समब्रुवन् कस्या पदानि चैतानि यातायानन्दसूनुना हंसन्यस्तः प्रकोष्ठायाः करेणो करिणायता अनया आराधितो नूनम् भगवान् हरिरीश्वरः यन्नो विहाय गोविन्दः प्रीतो याम् अनयद्रगः धन्या अहो अमीयाल्यो गोविन्दाग्र्यब्जरे नमः यान् ब्रह्मेशो रमादेवी ददुर्मूर्ध्यगनुत्तये तस्या अमूनि नक्षोभम् कुर्वन्त्युच्चैः पदानि यत् एकापहृत्य गोपीनाम् रहो भुङ्क्तेऽच्युताधरम् न लक्ष्यन्ते पदान्यत्र कस्यानूनं तृणाकुरैः हिद्यत् सुजाताङ्घ्रितलाम्
निन्ये प्रेयसीं प्रियः लक्ष्यन्ते पदान्यत्र तस्यान्नो नृणां पुरैः चिद्यत्सुजाकान्वितलां पुण्ये प्रेयसीं प्रियः इमान्यधिकमग्नानि पदानि वहतो वधू गोप्यः पश्यत कृष्णस्य हाराक्रान्तस्य कामिनः अत्रावरोपिता कान्ता पुष्पहेतोर्महात्मना अत्र प्रसूनावचयः प्रियार्थे प्रेयसा कृतः प्रपदाक्रमणे येते पश्यता सकले पदे केशः प्रसाधनं त्वत्र कामिन्या कामिना कृतम् तानि चूडयता कान्ताम् उपविष्टमिह ध्रुवम् प्रेमेतया च आत्मरत आत्मा रामोऽप्यखण्डितः कामिनां दर्शयन् दैन्यम् स्त्रीणां चैव दुरात्मताम् इत्येवं दर्शयन्त्यस्ताः चेरुर्गोप्यो विचेतसः यां गोपीमनयत्कृष्णः विहायान्या स्त्रियो वने
सा च मेने तदात्मानं परिष्टं सर्वयोषिता हित्वा गोपी कामयाना मामसौ भजते प्रियः ततो गत्वा वनोदेशम् दृप्ता केशवमब्रवीत् न पारयेऽहं चलितुम् नयमां यत्र ते मनः एवमुक्तः प्रियामाह स्कन्द आरुह्यतामिति ततश्चान्तर्दधे कृष्णः सावधूरन्वतप्यत आनातरमणः प्रेष्ट क्वासि क्वासि महाभुज हास्यास्ते कृपणाय मे सखे दर्शय सन्निधिम् अन्विच्छन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेष मोहितां दुःखितां सखी अन्विच्छन्त्यो भगवतो मार्गं गोप्यो विदूरतः ददृशुः प्रियविश्लेष मोहितां दुःखितां सखी तया कथितमाकर्ण्य मानप्राप्तिं च माधवात् अवमानं च दौरात्म्यात् विस्मयं परमं ययुः ततो विशन्वनं चन्द्र
ज्योत्स्ना यावत् विभाव्यते ज्योत्स्ना यावत् विभाव्यते ज्योत्स्ना यावत् विभाव्यते तमः प्रविष्टमालक्ष्य प्रविष्टमालक्ष्य तमः प्रविष्टमालक्ष्य ततो निववृतु स्त्रियः निववृतस्त्रियः ततो निववृतस्त्रियः ततो विजन्मनं चन्द्र ज्योत्स्ना यावत् विभाव्यते तमः प्रविष्टमालक्ष्य ततो निववृतस्त्रियः तन्मनस्कास्ततालापाः तन्मनस्कास्तदालापाः तन्मनस्कास्तदालापाः तद्विचेष्टास्तदात्विकाः द्विजेष्टास्तदात्मिकाः तद्विजेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यः तद्गुणानेव गायन्त्यः तद्गुणानेव गायन्त्यः न आत्मागाराणि सस्मरुः आत्मागाराणि सस्मरो न आत्मागाराणि सस्मरो तन्मनस्कास्तदालापाः तद्विजेष्टास्तदात्मिकाः तद्गुणानेव गायन्त्यः न आत्मागाराणि सस्मरो पुनः पुलिनमागत्य पुलिनमागत्य पुनः पुलिनमागत्य कालिन्द्या कृष्णभावनाः कालिन्द्या कृष्णभावनाः कालिन्द्या कृष्णभावनाः समवेता जगुकृष्णम् समवेता जगत्कृष्णम् समवेता जगत्कृष्णम् तदागमनकाङ्क्षिताः गमनकाङ्क्षिताः तदागमनकाङ्क्षिताः पुनः पुलिनमागत्य कालिन्द्या कृष्णभावनाः समवेता जगत्कृष्णम् तदागमनकाङ्क्षिताः इति श्रीमद्भागवते महापुराणे श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे रासक्रीडायां पूर्वार्धे रासक्रीडायां पूर्वार्धे रासक्रीडायां कृष्णान्वेषणं नाम त्रिंशोऽध्यायः कृष्णान्वेषणं नाम त्रिंशोऽध्यायः कृष्णान्वेषणं नाम